संस्कृत भाषा विश्वस्त सर्वासु भाषासु प्राचीनतमा भाषा अस्ति। संस्कृत भाषा परिशुद्धा व्याकरण संबंधी दोषादिनिंदा संस्कृत भाषेति निगद्यते। संस्कृत भाषा एव भारतस्य प्राणभूता भाषा अस्ति। राष्ट्रस्य ऐक्यं च साधयति। जीवनस्य सर्व संस्कारेषु संस्कृतस्य प्रयोगः भवति। सर्वासां भाषाणां इयं जननी। संस्कृत भाषा सर्वे जनानां आर्याणां सुलभा शोभना गरिमामयी च भाषा आसीत्। वेदाः रामायणं महाभारतं भगवद्गीता इत्यादि ग्रन्थाः संस्कृत भाषायां एव विरचितानि। अस्याः भाषायाः महत्त्वं विदेश राज्येषु अपि प्रसिद्धम्। संस्कृत भाषायाः संरक्षणार्थम् अस्माभिः संस्कृत पठनं प्रचलनं च अवश्यं करणीयम्। संस्कृत वाङ्मय विश्व वाङ्मये स्वस्य अद्वितीयं स्थानं अलंकरोति। जयतु संस्कृतं जयतु भारतं। धन्यवाद। शक्ति संभृतं युक्ति संभृतं शक्ति संभृतं युक्ति संभृतं शक्ति युक्ति संभृतं भवतु भारतं। शक्ति युक्ति संभृतं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं। शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतम्। शस्त्रशास्त्रधारकं भवतु भारतम् भारतं भारतं भवतु भारतम्। उद्यमिनः सिद्ध्यन्ति कार्याणि न मनोरथे नहि सुपतस्य सिंहस्य प्रविशन्ति मुखे मृगाः। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तद अहं भक्त्यो अप्रेतम् अश्नामि प्रयतात्मनः। अर्थात जो कोई भक्त मुझे पत्र पुष्प फल जल आदि अर्पण करता है उस शुद्ध बुद्धि निष्काम प्रेमी भक्त का अर्पण किया हुआ पत्र पुष्प फल जल मैं सगुण रूप से प्रीति सहित खाता हूँ। One who offers me a leaf, a flower, a fruit, or even water, I delightfully partake it with pure consciousness. धन्यवाद। पुरा एकस्य नृपस्य एकः प्रियः वानरः आसीत्। एकदा नृपः सुप्तः आसीत्। वानरः व्यजनं तम् अविजयत्। तदेव एका मक्षिका नृपस्य नासिकायाम् उपविशति। यद्यपि वानरः वारं वारं व्यजनेन ताम् अवेजयत् तथापि सा पुनः पुनः नृपस्य नासिकायाम् उपविशति स्म। अन्ते सः मक्षिकां हन्तुं खड्गेन प्रहारम् अकरोत्। मक्षिकां तु उडि दूरं गच्छति किन्तु नृपस्य नासिकां छिन्न अभवत्। अत एव चेत् मूर्खजने सह मित्रता न उचित। धन्यवाद। यो मा पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। अर्थात जो पुरुष मुझे संपूर्ण भूतों में देखता है और संपूर्ण भूतों को मुझ में देखता है मैं उसके लिए कभी अदृश्य नहीं होता और ना ही वह मेरे लिए कभी अदृश्य होता है।